ज्येष्ठं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्यां ईश्यात् सार्वभौमत् सार्वायुषान्ताधा परार्धात् पृथिवे समुद्रपर्यन्ताय एकराणति तदर्पेश श्लोक विगीतो मरुतः परिवेष्टारो मरुतस्यावसनङ्गृहे आवीक्षितस्य कामप्रियेर्विश्वे देवा सभासद इति ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ महालक्ष्म्यै च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवीः प्रचोदयात् नानासुगन्धिपुष्पाणि यथा